आरम्भं करोतु। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नमः गुरुभ्यो नमः। धन्यवादः महोदय। धन्यवादः। अस्तु, गतकक्षायां वयं रघुवंशात् श्लोकद्वयं दृष्टवन्तः। किम् अभवत् अन्तिमश्लोके? अन्तिमश्लोके दिलीपस्य हस्त अस्- अस्तब्ध आ, सः स्व स्वस्य अर्पणं शरीरस्य अर्पणं सिंह कुम्भोदरसमीपम् आ, तस्य अग्रे स्थितः। अकरोत्। आ, उत्तमम्। तदनन्तरं किं भवति इति अद्यतनकक्षायां पश्यामः। अस्तु, दृश्यते वा? दृश्यते। आम्। अद्यापि श्लोकद्वयं कर्तुं प्रयत्नं कुर्मः। कः कर्तुम् इच्छति? रुक्मिणी महोदय, भवती कर्तुम् इच्छति वा? न श्रूयते रुक्मिणी महोदय। ओके, श्रूयते वा? इदानीं श्रूयते। नमस्ते महोदय। नमस्ते। तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता। उत्तमं। सम्पूर्णम् एकवारं पुनः पठतु। तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः उग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता। तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता। यस्मिन् समये दिलीपः सिंहस्य अग्रे स्थितः स्वस्य प्राणम् अर्पयितुं, तदा किं भवति? सः तु मनसि निश्चयं कृतवान्, इदानीं मम प्राणं गच्छति इति। अतः सः सिद्धः अभवत् प्राणत्यागं कर्तुं। तस्मिन् क्षणे किं भवति? पालयितुः। पालयितुः इत्युक्ते पालयितृशब्दः सो तस्य राजा दिलीपस्य पालनं राजा पालनं करोति। तस्य सः प्राणं त्यागं कर्तुम् उद्युक्तः। तस्मिन् समये किं भवति? पपात। पपात इत्युक्ते
पुष्पवृष्टिः अभवत् इट् फेल् हाँ, ड्राप् अपतत्। हाँ, पुष्पवृष्टिः अपतत्। विद्याधरहस्तमुक्ता पुष्पवृष्टिः पपात। हाँ, विद्याधराः इति केचन देवा। डेमि गाड् डेमि दे संस्कृते अहं प्रयत्नं करोमि। आम्, देवयोनयः इत्युच्यते। आम्, देवसमानाः परन्तु देवाः न। यथा किन्नर, किंपुरुष, गन्धर्व, अप्सराः एते सर्वे सन्ति, तादृशः विद्याधराः अपि सन्ति। अ, तेषां हस्तैः मुक्ता पुष्पवृष्टिः अपतत्। कुत्र अपतत्? अवाङ्मुखस्य उपरि आ, मुखस्य उपरि आ, अवाङ्मुखस्य उपरि आ, सिद्धः राजा दिलीपस्य उपरि पुष्पवृष्टिः आ, अभवत् इति सामान्य अर्थः। पठतु कृपया। सामान्यार्थः यदा यदा सिंहस्य आक्रमणम् अपेक्षिणः राजा दिलीपः सिंहस्य पुरतः अधोमुखः अधोमुखः स्थितः तदा तस्य उपरि पुष्पवर्षः अभवत्। अवगतम्? अवगतम्। सर्वेभ्यः अवगतं वा? अस्तु, पदविच्छेदं करोतु महोदय। तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातम् उग्रम् अवाङ्मुखस्य उपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता। उत्तमम्। तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातम् उग्रम् अवाङ्मुखस्य उपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता। सन्धिविच्छेदमपि करोतु कृपया। तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्य उपरि यण् सन्धिः। No, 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 no. I mean, गुणसन्धिः. Then पुष्पवृष्टिः पपात. Then विद्याधरहस्तमुक्ता नो सन्धिः न. अत्र सन्धिः अस्ति वा? अवाङ्मुखस्य अस्तु अस्तु अवाङ्मुखस्य अवाङ्मुखस्य पदमध्ये समासपदमध्ये सन्धिः अस्ति अस्तु पदमध्ये सन्धिः कर्तव्यमेव। अस्तु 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 महोदय क्षम्यताम्। कीदृशः सन्धिः अत्र? दट् इस् अनुनासिकसन्धिः। अनुनासिकसन्धि। ककारस्य पञ्चमवर्णः ञ इति आगच्छति। उच्चारणसमये अत्र सन्धिः अस्ति वा? अस्ति अस्ति महोदय। ऐ एम् ब्लाकिङ्ग् एव्रिथिङ्ग्। चिन्ता नास्ति, शनैः चिन्तयित्वा वदतु। I know that जिह्वामूलीय उपध्मानीय। उपध्मानीयः। अत्र वचनसमये अत्र अत्र सकारः भवितुम् अर्हति। पालयितुः प्रजानाम् उत्पश्यतः सिंह। अस्तु। पालयितुः प्रजानाम् उपध्मानीयः उत्पश्यतः सिंहनिपातं विसर्गस्य सकारादेशः
अवाङ्मुखस्य अवाक् मुखस्य अनुनासिकः मुखस्य उपरि मुखस्योपरि गुणसन्धिः अत्रापि पुष्पवृष्टिः पपात उपध्मानीयः पुष्पवृष्टिः पपात अग्रे व्याकरणांशः प्रतिपदार्थः तस्मिन् एतस्मिन् यदा यदा इत्यर्थः तत्र पदविवरणं किम् तस्मिन् तत् शब्दः सप्तमी विभक्ति एकवचनं इट्स् नपुंसकलिङ्गः तत्र इत्यहं मन्ये क्षणम् इति क्षणम् इति नपुंसकलिङ्गपदं क्षणः क्षणः पुल्लिङ्गः प्रादेशिकभाषासु तु क्षणम् इत्येव वयं वदामः संस्कृते क्षणः पुल्लिङ्गशब्दः अस्ति अस्तु ओके तत्क्षणे क्षणे अकारान्त पुल्लिङ्ग क्षणशब्दः सप्तमी विभक्ति एकवचनं निमेषः इति एकः अर्थः एकं सुभाषितमपि वयं दृष्टवन्तः किल क्षणशः पणशः धनं विद्याधनं दयेत् सत्यं सत्यं क्षणः कणसश्चैव संथिङ्ग् अस्ति पालयितुः पालयितुः पालयेत् अकारान्त ऋकारान्त पुल्लिङ्ग पालयितृ शब्दः षष्ठी विभक्ति एकवचनं साधु वा लिङ्गं किम् पुल्लिङ्गः पितृ ऋकारान्त पुल्लिङ्ग शब्द अस्ति अस्तु तद्दृष्ट्वा पितुः समानम् एवम् अस्ति इति चिन्तयति वा भवती महोदय अत्र सत्यं ऋकारान्त पालयितृ पाल् धातोः निजन्तं तदनन्तरं तृच् प्रत्ययः षष्ठी एकवचनं संरक्षकः इति अर्थः संरक्षकस्य सत्यं षष्ठी अहं शुद्धिं करोमि प्रजा अग्रे गच्छामि एकक्षणम् एकक्षणं महोदय लैट् प्रजानां प्रजा आकारान्तस्त्रीलिङ्ग प्रजाशब्दः षष्ठी बहुवचनं देशजनानाम् इत्यर्थे वर्तते तत् सत्यं सत्यं प्रजा इत्यस्य अन्यः अर्थः अपि अस्ति किल प्रजा इत्यस्य पुत्रः और पुत्री सत्यम् उत्पश्यतः जनानाम् उत्पश्यतः उत्पश्य ओके तदपि ऋकारान्त पुल्लिङ्गमेव इत्यहं इत्यहं मन्ये ऋकारान्त पुल्लिङ्ग
उत्पश्यतृ शब्दः षष्ठी उत्पश्यतः तत्र धातुः कः? दृश् धातुः दृश् धातुः धातुः कस्य विषये अस्ति? दिलीपस्य विषये। पालयितुः उत्पश्यतः प्रायः विशेषणानि सन्ति। अवाक्मुखस्य एतदपि षष्ठीविभक्ति। षष्ठी विभक्ति तस्य उपरि एवं चिन्तनीयम्। ओके अकारान्तपदमस्ति शत्रुप्रत्ययः। ओके दृश् शत्रु षष्ठी एकवचनम्। ओके शत्रुप्रत्यय उत्पश्यत् इति प्रातिपदिकम् अत्रापि टङ्कणदोषः अस्ति। अर्थः कः? अर्थः प्रजाः दिलीपं पश्यन्ति स एव अस्माकं रक्षकः इति। एवं नास्ति। काङ्क्षतः अपेक्षिणः सः सिंहनिपातम् उत्पश्यतः सिंहस्य आक्रमणं सः अपेक्षितः अस्ति. He is expecting the Simha to kill him. So expectant person इत्यर्थः. ओके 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 अग्रे गच्छतु। सर्वेभ्यः अवगतं वा उत्पश्यतः इत्यस्य अर्थः? One who is expecting इत्यर्थः। उत्पश्यतः ओके सिंहनिपातं अकारान्त पुल्लिङ्ग सिंहनिपातशब्दः द्वितीया विभक्ति एकवचनं सिंहस्य हरेः समीपे इत्यर्थः। न सिंहनिपातं दिलीपस्य विषये अस्ति। सो यः सिंहस्य समीपं गतवान् तम् तत्र न एवं न सिंहस्य आक्रमणम् एकक्षणं सिंहनिपातं सिंहस्य आक्रमणम् अपेक्षितः उत्पश्यतः अपेक्षिणः अवाङ्मुखस्य उपरि पुष्पवृष्टिः पपात. The one who is expecting the attack by the lion or the one who on him the pushpavrushtihi abhavat iti चिन्तयतु. सिंहनिपातम् उत्पश्यतः ओके अस्तु सत्यं सिंहनिपातम् उत्पश्यतः अवाङ्मुखस्य उपरि पुष्पवृष्टिः पपात. अत्र एकम् अन्यं विषयमस्ति. साधारणतया उत् इति किं सूचयति? लुकिंग अप ऊर्ध्वमुखः. अतः सः दिलीपः सिंहं पश्यति. he holds his head up and looks at the lion expecting him to attack. So यत्र कुत्रापि उत् इति दृश्यते चेत् एवं चिन्तयन्तु. ओके उग्रम् अकारान्त
उग्र अकारान्तपुल्लिङ्ग उग्रशब्दः द्वितीया विभक्ति एकवचनं निपातम् उग्रम् उत्पश्यतः सो तद् सिंहस्य विषये सिंहस्य भावः भावं सूचयति इति अहं मन्ये उग्रं सिंहनिपातम् सिंहनिपातम् अर्थः कः? अतः उग्रम् उग्रम् इति चेत् क्रोधं भीकरं भयङ्करं रौद्रं रौद्रं might be better रौद्रं उग्रं सिंहनिपातम् उत्पश्यतः अवाङ्मुखस्य उपरि पुष्पवृष्टिः पपात। समासस्य विषये अग्रे पश्यामः। ओके सो अवाङ्मुखस्य अवाङ्मुखशब्दः पुल्लिङ्गः अकारान्तपुल्लिङ्ग अवाङ्मुखशब्दः षष्ठी एकवचनं अवाङ्मुखः दिलीपस्य मुखः अपेक्षित I mean तस्य अपेक्षा expectant अधोमुखः सत्यम् उत्पश्यतः इव अस्ति। अग्रे अहं वक्ष्यामि तस्य विषये। अवाक् इति एका दिक् अस्ति। एका कथमस्ति दिक् दिशा दिशा अग्रे मया लिखितं कुत्र लिखितम् अस्तु समासानां विषये यदा पश्यामः तस्मिन् समये दर्शयामि। साधारण अर्थः अस्ति अधोमुखस्य उत्पश्यतः समानार्थः लुकिंग अप अधो I thought was looking down अधः क्षम्यताम् so utpashyatah should be more like expecting rather expecting अवाक् निशब्दः किं महोदय वाक् इत्युक्ते वाणी रैट् अत्र मयापि एवमेव चिन्तितमस्ति परन्तु किञ्चित् भिन्नः अस्ति अत्र न वाक् अवाक् इति न अत्र दिशा अस्ति लुकिंग इत्यर्थः उपरि अग्रे गच्छामि गच्छतु उपरि उपरि अव्ययम् अव्ययम् अर्थः तस्य मुखस्य तस्य मुखे आन् टाप् तस्मिन् एवमपि वक्तुं शक्नुमः ऊर्ध्वम् ओके पुष्पवृष्टिः ओके ओके पुष्पवृष्टिः इकारान्त स्त्रीलिङ्ग पुष्पवृष्टिशब्दः प्रथमा विभक्ति एकवचनम् अर्थः कः अर्थः पुष्पाणां वर्षः इति सत्यं पुष्पवर्षः कुसुमवर्षः पपात पपात पत् पत् पपात पत् पत् धातुः भ्वादिगण इत्यहं मन्ये लिट् लकारः प्रथमपुरुष एकवचनम् अर्थः कः अर्थः
अपतत् पतत् सत्यं पतितवान् अपतत् निपतत् निपतित पतितवती तत्र हाँ पुष्पवृष्टिः अस्ति हाँ पतितवत्यः न पुल्लिङ्गि न पतितवती पतितवत्यौ एकवचने अपि अस्ति महोदय पत् धातोः कर्तरि लिट् लकारः परस्मै प्रथमा पुरुषः एकवचनं निपतित अपतत् इत्यर्थः विद्याधर हस्तमुक्ता विद्याधर हस्तमुक्ता शब्दः आकारान्त स्त्रीलिङ्ग प्रथमपुरुषः एकवचनं विद्याधराणां हस्तेभ्यः कुसुम कुसु कुसुमवर्षः विद्याधराणां हस्तेभ्यः विसृष्टा सत्यं विद्याधराणां करैः विसृष्टा अत्रापि विद्याधरः इति विद्यां धरति इति विद्याधरः एवम् अस्ति वा न वा इति अहं न जानामि परन्तु तत्र तु यथा गन्धर्वः यक्षः अस्ति विद्याधरः अपि नाम अस्ति अतः विद्याधर इति एकमेव पदम् इव स्वीकर्तव्यं तत्र समासः न कर्तव्यः विद्याधर गन्धर्व गानविषये उत्तमतमाः किन्नराः तन्तुवाद्यविषये उत्तमाः विद्याधरः कस्मिन् विषये सन्ति विद्याशास्त्रविषये अतः विद्यां धरति इति विद्याधरः साधु एव वा I think so. न जानामि आम् गन्धर्वगानम् इति उच्यते सत्यम् Anyway. अस्तु धन्यवादः हर्ष महोदय अग्रे अत्र कोशे अस्ति वदतु I thought, is it done? Yes. Yeah. धन्यवादः वदतु अस्तु कोशे एवं दीयते यक्ष राक्षस गन्धर्व सिद्ध किन्नर गुह्यक विद्याधर अप्सरस् भूत पिशाच देवयोनि एते सर्वे देवयोनयः so they are like devas but not exactly so these are all groups of beings and Vidyadharas are one of them. राक्षसाः अपि सत्यम् एवं कोशे दीयते यक्ष राक्षस अत्र दीयते तदनन्तरं पश्यन्तु अस्तु हर्ष महोदय अग्रे करोतु कृपया समासानां विषये सिंहनिपातम् सिंहनिपातम् सिंहस्य दृश्यते सिंहस्य निपात षष्ठी तत्पुरुष सिंहस्य निपातः तं षष्ठी तत्पुरुषः सत्यम् अवाक् मुखस्य अत्र न वाक् अवाक् इति न अवाक् इति दिशा अस्ति डाउनवर्ड इत्यर्थः okay so disha but
मुखस्य सो दिलीपस्य विषये अस्ति दिशा सो दिशा इत्यस्य विषये नास्ति मुखस्य विषये अस्ति वा न दिलीपस्य विषये अस्ति अतः दिलीपस्य विषये हम्म, अवाक मुखं यस्य सः आ, तस्य कीदृशः समासः षष्ठ्यर्थ समानाधिकरण बहुव्रीहि अवाक् मुखं यस्य सः तस्य षष्ट्यर्थ समानाधिकरण बहुव्रीहि उत्तमम् अत्र पश्यतु प्राक् प्रत्यक् उदक् अवाक् इति अस्ति प्राक् इत्युक्ते जानीमः एव प्राक् इत्युक्ते किम् न जानाति कोऽपि जानाति वा पूर्वदिशि Yeah. पूर्व प्राक् पूर्वदिशा प्रत्यक् पश्चिमदिशा उदक् उत्तरदिशा अवाक् इति दक्षिणदिशा अस्ति साधारणार्थः एवमेव प्राक् अग्रे पश्यति चेत् प्राक् पृष्ठभागे दृश्यति चेत् प्रत्यक् उपरि उदक् अधः अवाक् सो अपवर्ड् फॉर्वर्ड बैकवर्ड अप डाउन एवमपि वक्तुं शक्नुमः आम् usually that's how all the directions are also correlated with up and down, right? East is front, west is back, north is up and south is down एवं साधारण पद्धतिः अस्ति पुष्पवृष्टिः महोदय पुष्पाणां वृष्टिः हाँ, षष्ठी तत्पुरुष पुष्पाणां वृष्टिः षष्ठी तत्पुरुष प्रश्नः अस्ति वा for somebody महोदय अवाक मुखस्य like हाँ. when you say is it looking in all the directions or like No, what no, it no, is no, no. that Prak looking east or looking in front. Pratyak looking back or looking west. Udak looking up or north. Avak looking down or looking south. So atra adaha drusht pashyati. So looking down. looking down? Okay. Avagatam? Because Hmm. in Hindi also like अवाक मुख से देखता रह गया but that चकितः सत्यम् yeah. तत्र तदपि वक्तुं शक्नुमः चकितः शाक् विद्या हस्तमुक्ता विद्याधर विद्याधरस्य हस्त अत्र बहवः सन्ति विद्याधराः सो विद्याधराणां हस्त सो षष्ठी तत्पुरुष हस्ताः एकमेव हस्तं नास्ति किल रैट् हस्ताः विद्याधराणां हस्ताः किं भवति मुक्त विद्याधराणां हस्ताः समर्थपदं किं भवति विद्याधर हस्ताः हस्ताः ऐ थिङ्क् प्रथमं हस्तमुक्ता कर्तुं शक्यते हस्तात् मुक्ता अत्र प्रायः कर्तुं शक्यते परन्तु हस्तात् मुक्तः कुर्मः चेत् हस्तम् एकवचनम् आगच्छति किल परन्तु अत्र बहवः सन्ति बहुवचनम् अस्ति हस्ताः ओके सो विद्याधराणां हस्ताः षष्ठी तत्पुरुष समस्तपदमपि वक्तव्यं विद्याधराणां हस्ताः विद्याधरहस्ताः विद्याधरहस्त
हस्ताः मुक्ताः. So विद्याधर हस्तेभ्यः मुक्ता. So सत्यं। पंचमी तत्पुरुष. पञ्चमी स्वीकर्तुं शक्यते। विद्याधरहस्ताः विद्याधराणां हस्ताः तृतीया अपि स्वीकर्तुं शक्यते। विद्याधरहस्तैः मुक्ताः मुक्ता विद्याधरहस्तमुक्ता। पञ्चमी अपि स्वीकर्तुं शक्यते। अस्तु, सर्वेभ्यः अवगतं वा अत्र? महोदय हम्म, महोदय वृष्टिः अपि च मुक्ता पदद्वयम् अपि व्याकरणविशेषं करणीयं वा? न अवगतम्। No, Vrishtihi is, it's like an mukta is a tapratyaya from much dhatuhu. अस्तु अस्तु अस्तु, सत्यं। मया न लिखितं। सत्यं। मुच्युक्तप्रत्यया स्त्रीलिङ्ग। सत्यं। And Vrishtihi api हाँ, tapratyaya strilinga for dhatuhu. What is the अनन्तरं dhatu? पश्यामः। Okay. अग्रे करोतु हर्षमहोदय। आम्. क्रियापदं पपात. So का पपात, पुष्पवृष्टिः पपात. पुष्पवृष्टिः पपात. कदा पपातः, कदा पपात, क्षणे पपात. तस्मिन् क्षणे एवं। एकमेव पदं तस्मिन् क्षणे. उपरि ऐ डोण्ट् नो कस्य अत्र विद्याधरहस्तमुक्ता उपयोक्तुं शक्नुमः वा? आम्. का पपात विद्याधरहस्तमुक्ता. एवं वा? अत्र वर्षः कुत्रापि पतति। न अवगतं महोदय. विशेषणं विद्याधर. विशेषणं भवितुम् अर्हति वा? आम्. सो कीदृशं पुष्पवृष्टिः. अत्र स्त्रीलिङ्गं पदमस्ति। कीदृशी कीदृशी पुष्पवृष्टिः विद्याधरहस्तमुक्ता पुष्पवृष्टिः. तस्मिन् क्षणे कस्य उपरि पपात. पालयितुः उपरि पपात. कीदृशस्य पालयितुः प्रजानां पालयितुः. न, षष्ठी अस्ति। केषां पालयितुः। रैट्. केषां पालयितुः प्रजानां पालयितुः. कीदृशस्य पालयितुः उत्पश्यतः पालयितुः. पुनः कीदृशस्य पालयितुः अवाक्मुखस्य. केन केन. न न एतत् अत्र द्वितीया टङ्कणं। द्वितीया. कम्
हाँ कम उत्पश्यतः सिंह निपातम उत्पश्यतः कीदृशं सिंह निपातम उग्रम हाँ सिंह निपातम हाँ उपरि अहं कृतवती वा? कस्य उपरि हाँ या अस्तु। कृतवती धन्यवादः। का पपात पुष्पवृष्टिः पपात। कीदृशी पुष्पवृष्टिः विद्याधरहस्तमुक्ता। कुत्र पपात उपरि पपात कस्य उपरि प्रजानां पालयितुः। भिन्नमपि कर्तुं शक्नुमः मिलित्वा अपि कर्तुं शक्नुमः। आम्, तदनन्तरं कीदृशस्य पालयितुः अवाङ्मुखस्य अवाङ्मुखस्य पुनः कीदृशस्य पालयितुः उत्पश्यतः किम् उत्पश्यतः सिंहनिपातं कीदृशं सिंहनिपातम् उग्रं कदा तस्मिन् क्षणे। सत्यम् उत्तमम्। तत्र द्वितीया कर्तव्यम्। क्षम्यताम्। अन्वयक्रमः कः? ओके तस्मिन् क्षणे सिंहं सिंहनिपातम् उग्रं सिंहनिपातम् उत्पश्यत अवाक्मुखस्य प्रजानां पालयितुम् उपरि विद्याधरहस्तमुक्ता पुष्पवृष्टिः पपात उत्तमम्। तस्मिन् क्षणे उग्रं सिंहनिपातम् उत्पश्यतः अवाक्मुखस्य प्रजानां पालयितुः उपरि विद्याधरहस्तमुक्ता पुष्पवृष्टिः पपात। उत्तमम्। धन्यवादः अस्तु। सर्वैः अवगतं वा? अग्रे कुर्मः। राजश्री महोदय कृपया पठतु। नमस्ते महोदय। उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थित मुत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रत प्रस्रविणीन सिंहम्। अत्र प्रस्रविणीम् अत्र font I have to change the font to see the क्षम्यता। पुनः पठतु। उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्य निशम्योत्थित उत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रत प्रस्रविणीं सिंहम्। उत्तमम्। उत्तिष्ठ वत्सेत्य वत्सेत्यं क्षम्यताम्। उत्तिष्ठ अमृतायमानं वचो निशम्योत्थित उत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रतः प्रस्रविणीं न सिंहम्। तदा किं भवति? पुष्पवृष्टिः भवति। तदनन्तरं किं भवति? वाणी श्रूयते। उत्तिष्ठ वत्स इति वाणी श्रूयते। उत्तिष्ठ उत्तिष्ठ वत्स अमृतायमानम् इत्युक्ते अमृतम् अमृतम् मान मान कदा आगच्छति? मान मान
शानच् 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 प्रायः किं तत्र अर्थः कः प्रायः अमृतम् अमृतायमान अमृताय अमृतपूर्णम् अमृतम् इव अमृतायमानं वचः उत्तिष्ठ वत्स इति अमृतायमानं वचः निशम्य वयं निशम्य इति इतः पूर्वं दृष्टवन्तः कः अर्थः न स्मरामि महोदय श्रुत्वा ह? श्रुत्वा ओ श्रुत्वा निशम्य उत्थितः सन् ददर्श ददर्श इत्युक्ते दृष्टवान् दृष्टवान् इतः पूर्वमपि ददर्श इति पदं वयं बहुवारं दृष्टवन्तः कुत्र रघुवंशे एव रघुवंशे दृष्टवन्तः वा संक्षेपरामायणे बहुवारं दृष्टवन्तः आम् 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 आम्। लङ्कां ददर्श महोदय अस्तु राजा ददर्श जननीम् इव स्वां जननीम् इव गां प्रस्रविणीं गाम् अग्रतः ददर्श न तु सिंहं दृष्टवान् इति अर्थः यदा पुष्पवृष्टिः अभवत् तस्मिन् समये राजा दिलीपः उत्तिष्ठ वत्स इति अमृततुल्यं वचनं श्रुतवान् तत् श्रुत्वा सः उत्थितः उत्थाय किं भवति सः स्वां जननीमिव स्वस्य मातरम् इव गां ददर्श न तु सिंहं ददर्श so the last scene he saw was the simha so when the pushpa vrishti happened he was expecting to see the simha parantu gam dadarsha na tu simham dadarsha avagatam अस्तु महोदय एकः संशयः उत्थित इति पदं द्विवारं अस्ति तत्र निशम्योत्थितम् उत्थित so we do the padavicheda we'll find okay सामान्यार्थः हे वत्स उत्तिष्ठ इति वचनं श्रुत्वा प्रोद्धतः राजा दिलीपः अग्रे प्रेमपूर्णां नन्दिनीम् अपश्यत् सिंहं न अपश्यत् सुलभमेव किल सर्वेभ्यः अवगतं वा सर्वैः राजा दिलीपः अग्रे नन्दिनीम् अपश्यत् सिंहं न अपश्यत् सः सिंहम् अहं पश्यामि इति चिन्तयति किल सिंहस्य खादनं विषये सः सिद्धः परन्तु तस्मिन् समये किं भवति सः हे वत्स उत्तिष्ठ इति वचनं श्रुतवान् श्रुत्वा प्रोद्धतः उत्थितः he got up and what happened agre premapurnam nandinim apashyat so instead of the simha he saw a loving nandini avagatam अस्तु सर्वैः अवगतं वा अस्तु पदविच्छेदं करोतु कृपया उत्तिष्ठ वत्स इति अमृतायमानं वचः निशम्य उत्थितः सन् ददर्श राजा जननीम् इव स्वां गाम् अग्रतः प्रस्रविणीं न सिंहम् उत्तमम् उत्तिष्ठ वत्स इति अमृतायमानं वचः निशम्य उत्थितः सन्
ददर्श राजा जननीम् इव स्वां गाम् अग्रतः प्रस्रविणीं न सिंहम्। सन्धिकार्यं सन्धिविच्छेदमपि करोतु। उत्तिष्ठ वत्स इति गुणसन्धि वत्सेति वत्सेति अमृताय यणसन्धि अमृताय मानम् अनुस्वारसन्धि वचोः वचः विसर्गस्य उत्तमं गुणं निशम्योत्थित गुणसन्धि उत्थितम् उत्थितः तत्र किमपि नास्ति ददर्श राजा जननीम् इव स्वां तत्र अनुस्वारसन्धि गाम् अग्रतः प्रस्रविणीम् अनुस्वारसन्धि न सिंहम्। उत्तमम्। वत्स इति वत्सेति गुणसन्धिः इति अमृतायमानम् इत्यमृतायमानं यण् सन्धिः वच निशम्य विसर्गस्य उत्वं निशम्य उत्थितं निशम्योत्थितं पुनः गुणसन्धिः तदनन्तरम् अनुस्वारसन्धिः। अस्तु। उत्तिष्ठ उत्तिष्ठ स्थादातु मध्यमपुरुष एकवचनम्। क्रियापदं वा नामपदं वा किं पुरुष मध्यमपुरुष तत्र उपसर्गः अस्ति वा? उत् कीदृशः लकारः? लोट् लकार। लोट् लकार। लोट् लकार स्थादातु उत् उपसर्ग स्थादातु मध्यमपुरुष एकवचनम्। उत्तमम्। ऊर्ध्वी भव इत्यर्थः। ऊर्ध्वी भव। वत्स वत्सः सम्बोधनप्रथमा अकारान्त पुल्लिङ्ग वत्स शब्दः सम्बोधनप्रथमा एकवचनम्। अर्थः वत्स बाल पुत्र इति वत्स उत्तिष्ठ वत्स इति एवं अव्ययमस्ति एवं सदृशम् एवम् अमृतायमानं शानच् प्रत्यय अमृतायमान शब्दः अकारान्त पुल्लिङ्ग अमृतायमान शब्द द्वितीय विभक्ति एकवचनम्। शत्रु शानच् प्रत्यय अर्थः अमृतमिव। अमृत क्यङ् इति प्रत्ययः अस्ति अग्रे वक्ष्यामि तस्य विषये। शानच् प्रत्यय अमृततुल्यं सुधासमानं। वचः सकारान्त पुल्लिङ्ग वचः शब्दः प्रथमा एकवचनम्। वचः वचसि वचांसि न नपुंसकलिङ्ग सकारान्त नपुंसकलिङ्ग वचः शब्दः। अर्थः वचः इत्युक्ते वाक् वाक्यं वचनं किमपि उक्तिं भाषितं इत्यपि वक्तुं शक्नुमः। निशम्य ल्यबन्तं नि उपसर्ग ल्यबन्तम् अव्ययम् निशम्य दृष्ट्वा न श्रुत्वा नि उपसर्गः शम्यति धातुः ल्यप् प्रत्ययः। श्रुत्वा उत्थितं स्थादातु उत् उपसर्ग थ प्रत्यय उत्थित शब्द अकारान्त नपुंसकलिङ्ग उत्थित शब्द द्वितीय विभक्ति उत्थितम्।
थ प्रत्यय अर्थः कः? उत्थितं यः उत्तिष्ठवान्। अत्र किञ्चित् भिन्नः अस्ति। उत्तिष्ठ वत्स इति उत्थितम् अमृतायमानम् उत्थितं वचः निशम्य ओ उत्थितं वचः उक्तम् उक्तं इत्यर्थः। वचः किञ्चित् भिन्नः अस्ति। उत्पन्नम् उत्पन्नम् उक्तम् ओ अत्र उत्थितम् अमृतायमानम् इति विशेषणानि सन्ति वचः इत्यस्य। उत्थितम् अमृतायमानं वचः। अत्र कालिदासस्य प्रभावं पश्यन्तु। उत्तिष्ठ उत्थित उत्थितम् उत्थितः। सो ओन्ली ही कैन डू ऑल दिस। भाषायाः उपरि तस्य किमस्ति प्रावीण्यमस्ति। उत्थितम् इत्युक्ते युक्तम् उक्तम् उक्तम् उत्पन्नम् उक्तम्। सो द उत्तिष्ठ वत्स दट् उत्थितं वचः दट् स्पोकन् वर्ड् वाक्यं निशम्य श्रुत्वा। सो हे वत्स उत्तिष्ठ इति उत्थितं वचः निशम्य उक्तं वाक्यं श्रुत्वा। अवगतम्? अस्तु। उत्थितः स्थाधातु उपसर्ग अकारान्त नपुंसकलिङ्ग उत्थित शब्दः थ प्रत्यय एकवचनम्। अत्र नपुंसक कस्मिन् विषये कस्य विषये? पुल्लिङ्गशब्दमस्ति। उत्थितः राजा ददर्श। पुल्लिङ्गशब्दम्। अर्थः कः? उत्थितः यः उत्तिष्ठवान् सत्यम्। ऊर्ध्वमुखः। सन् सन्तौ सन्तः। तत्र धातुः कः? अस् धातुः इति। अस् धातुः कः प्रत्ययः? कः प्रत्ययः? कोऽपि स्मरति वा? शत्रुप्रत्ययः। शत्रुप्रत्ययः। तत्र राजश्री महोदय तत्र प्रातिपदिकं किम्? अस् धातु। धातुः अस् अस्ति। प्रातिपदिकं सत् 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 तकारान्त तकारान्त पुल्लिङ्ग सत् शब्द प्रथमा एकवचनं सन्। प्रथमा एकवचनं शत्रुप्रत्यय। शत्रु शत्रु। ददर्श ददर्श दृश् धातु लिट् लकार प्रथम पुरुष एकवचनं ददर्श दृष्टवान्। सत्यं। दृश् धातु लिट् लकारः परस्मै कर्तरी प्रयोगः प्रथमपुरुष एकवचनं दृष्टवान् अपश्यत् राजा। राजा नकारान्त पुल्लिङ्ग राजन् शब्दः प्रथमा एकवचनं राजा। अर्थः तत्र नृपः नृपः नृपतिः दिलीपः। जननीम् इकारान्त स्त्रीलिङ्ग जननी शब्दः द्वितीया एकवचनं जननीम् इव मात् जननीं द्वितीया अस्ति तो द्वितीया विभक्ति मातरं मातरम् इव सदृशम् अव्ययम् स्वां स्वस्य स्वाम् इत्युक्ते
अहं मन्ये तत्र द्वितीया विभक्ति अस्ति हम्म स्वां जननीं द्वितीया विभक्ति अस्ति स्वां जननीं राजा स्वां जननीं ददर्श स्वां जननीं इव गां ददर्श स्व आकारान्त स्त्रीलिंग शब्दं सत्यं स्त्रीलिंग स्वा शब्दं द्वितीया एकवचनं अर्थः स्वस्य जननी स्वस्य स्वस्य नो चेत् आत्मानम् आत्मानं गाम् ओकारान्त स्त्रीलिंग गोशब्दः द्वितीया एकवचनं गां धेनुं धेनुं नन्दिनीं नन्दिनीं नन्दिनी अग्रतः अग्रतः थ प्रत्यय अग्रत अकारान्त पुल्लिंग अग्रत शब्दः थ प्रत्यय प्रथमा एकवचनं नगरतः सीतातः रामतः गतसप्ताहे एव वयं दृष्टवन्तः पंचमी पञ्चम्यर्थः परन्तु अव्ययमस्ति अग्रतः इत्युक्ते अग्रतः इन् फ्रंट इन् फ्रंट एव परन्तु अत्र पुरतः अग्रे इत्यर्थः पुरतः इति स्वीकरोतु पञ्चम्यर्थः तत्र थ प्रत्यय नास्ति वा तत्र अव्ययमस्ति गतसप्ताहे एव वयं दृष्टवन्तः किल भवतः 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 सत्यं भवतः भवतः तत्रापि अव्ययमस्ति फ्राम् यू तत्र पञ्चम्यर्थः अत्र अग्रतः इत्युक्ते अग्रे अग्रे अत्र पञ्चमी अर्थः नास्ति पञ्चमी अर्थः नास्ति पञ्चम्यर्थः नास्ति अस्तु अग्रतः पृष्ठतः प्रस्रविणीं श्रवणम् इत्युक्ते श्रवणम् इत्युक्ते फ्लोयिङ्ग् वहति वाहिनी वाहिनी प्रस्रविणी प्र उपसर्ग कृ धातुः श्रवणं स्रवति इति भवति स्रविणी सत्यं प्रस्रविणीं प्रस्रविणी ईकारान्त एतत्तु नामपदमस्ति तो ईकारान्त स्त्रीलिंग प्रस्रविणी शब्द द्वितीया एकवचनं द्वितीया एकवचनम् अर्थः कः प्रस्रविणीं गां यः दुग्धं वहति स्रवति वहति वहति स्रवति स्नेहेन प्रवृत्त क्षीरधारम् इति सौम्यमहोदयया दीयते अत्र कः स्रवति नन्दिनी न नन्दिनी न स्रवति तस्याः मिल्क् इति किं क्षीरं दुग्धं श्रवति दुग्धं श्रवति so she who is giving milk not giving milk but whose milk is overflowing ityartah evam स्वीकर्तव्यम् so she is kada धेनुः दुग्धं ददाति
यदा वत्सः बुभुक्षः अस्ति नो चेत् वत्सस्य उपरि अ, प्रीतिः आगच्छति. So out of love she gives, right? So she she is so impressed, and she is so looking at the sacrifice that Dilipa was ready to make. Her motherly tendencies came out, and her milk started flowing. Evam artham kartavyam. अस्तु. स्रविणी तस्य धातुः कः इति अहं I think सा वाका एव अमृतधारा. स्रवति इति. Yes, स्रवति. स्रवति स्रवति अत्रापि पश्यतु बहुवारं कोशे ददर्श राजा जननीमिव स्वां कामग्रतः प्रस्रविणीं न सिंहम्. बहुवारं रघुवंशात् अस्ति स्रवति. कालिदासस्य वाक् एव प्रमाणं तत्र. बहुवारम् एवमेव अस्ति. स्रु धातुः. स्रवति स्रवतः स्रवन्ति. वृष्टिः द्रष्टव्यं किल. तिन् प्रत्ययः अस्ति. वृष् तिन् प्रत्ययः ओके अस्ति. तत्र समासाः न सन्ति, समस्तपदानि न सन्ति. अस्तु, धन्यवादः राजश्री महोदय. सुधा महोदय, भवती आकाङ्क्षाक्रमेण अन्वयं करोतु कृपया. प्रयत्नं करोमि महोदय. करोतु. उत्तिष्ठ इति क्रियापदं. क्षम्यतां, ददर्श इति क्रियापदम्. ददर्श कः ददर्श? राजा. उत्तमम्. दृशः राजा ददर्श. Can I say उत्थितः? उत्थितः सन् इति. उत्थितः सन् राजा ददर्श. सत्यम्. उत्थितः सन् राजा. सन् राजा ददर्श. Then उत्थितं जननीं somehow. Then कदा कदा उत्थितः निशम्य. यत्र कुत्रापि निशम्य ल्यबन्तम् आगच्छति. किं कृत्वा? किं कृत्वा? आं महोदय. किं कृत्वा उत्थितः निशम्य किं निशम्य वचः कीदृशं वचः? अमृतायमानं वचः. and then again उत्थितं पुनः कीदृशं
अमृतमानं वचः उत्थितं हाँ then काम काम उत्थितं काम अमृतायमानं वचः उत्थितं गां न गाम ददर्श गाम ददर्श ओ who did he see he saw the cow ओ गां ददर्श हाँ कीदृशी गां ईदृशीं गाम कीदृशीं गां जननीम् इव स्वां स्वां स्वाम then जननीमिव जननीम् इव गां हाँ ददर्श हाँ अगेन् पुनः कीदृशीं गां प्रस्रवणीं गां हाँ and then इव then what he didn't see हम्म uh, can I go with na dadarsha? हम्म If I go with na dadarsha, kaha na dadarsha agratah simham न uh, कः कः न ददर्श वा who did aha not see okay who did kam no kam कम न kam kam na dadarsha simham na dadarsha हाँ kutra agratah हाँ उत्तमम् कः ददर्श राजा ददर्श कीदृशः राजा उत्थितः सन् राजा किं कृत्वा ददर्श निशम्य ददर्श किं निशम्य वचः निशम्य कीदृशं वचः उत्थितं वचः पुनः कीदृशं वचः अमृतायमानं वचः किं वचः निशम्य we didn't do this oh uttishta okay किं वचः निशम्य तदर्श उत्तिष्ठ वत्स इति वचः निशम्य ददर्श कां ददर्श गां ददर्श कीदृशीं गां प्रस्रविणीं गां कामिव गां ददर्श स्वां जननीमिव कुत्र अग्रतः कं न ददर्श सिंहं न ददर्श उत्तमम् अन्वयक्रमं करोतु ताका अमृतायमानं नो नो उत्तिष्ठ वत्स इति अमृतायमानं वचः निशम्य नो I can go with Raja राजा अमृतायमानम् उत्तिष्ठ वत्स इति वचः निशम्य उत्थितं निशम्य उत्थितं निशम्य जननीम् इव गां स्वां जननीम् इव गाम् अग्रतः ददर्श प्रस्रवणीं प्रस्रवणीं जननीम् इव प्रस्रवणीं गाम् अग्रतः ददर्श न सिंहं सत्यं ददर्श सत्यम् उत्तिष्ठ वत्स इति अमृतायमानम् उत्थितं वचः निशम्य उत्थितः सन् राजा प्रस्रविणीं गां स्वां जननीमिव अग्रतः ददर्श सिंहं न उत्तमम् अत्र प्रश्नाः सन्ति वा अस्तु अत्र अग्रतः इति कीदृशं पदम् इति पश्यामः
in front. अस्तु अग्रे in front. पञ्चम्यर्थः सप्तम्यर्थः अस्ति. सामने आगे प्रथमे पुरः पुरः अस्तु. So taha will come for ta pratyaya, panchamyartha and saptamyartha also. Good to know. Saptamyarthe tas इति. अस्तु. अत्र एकं पदं दृष्टवन्तः अमृतायमानम् इति. तत्र अमृत क्यङ् इति एकः प्रत्ययः अस्ति. अत्र ऋत्विका महोदय नामधातुः इति कः इति पाठितवती वा? आं महोदय. नामधातुः इत्युक्ते धातोः फ्रम् धातु प्रातिपदिकात् उत्पन्नः धातोः उत्पन्नः it is a dhatu that has come from a नामपदम्. Namapada. Namapada plus Rishabhiyati, etc. पुनः Rishabhiyati ityukte Rishabha iva acharati ityartah. वृषभः इव आचरति कः अस्ति? No, that's an udharanartham. I understood. What is the padam? That is the namadhatu. No. Vrishabha iva acharati is what? It's a nama. It's a no. What is the pada you said? I couldn't hear you. Vrishabha iva acharati iti. Iti rishabhiyati. वृषभीयति. अस्तु, धन्यवादः. एवमेव अस्ति. नामपदेभ्यः धातोः निर्माणं भवति. सो सम नामपद प्लस सम प्रत्यय will give you a dhatu. That type of dhatu is called a nama dhatu because it comes from a namapada. Atra amrita iti namapadam asti. Kyang iti kopi pratyaya asti. तस्मात् अमृताय इति नाम धातुः आगच्छति. सो अमृताय is the dhatu itself. So अमृतम् इव आचरति अमृतायते इत्यर्थः. So it behaves like a amrita or it is like amritam. And then amrutaya. So this nama dhatu plus shanach pratyaya. So we know that shanach and shatru are applied to dhatu. Pat plus shanach will give you what? Shatru will give us what? Patita. Patitavat. So we add shatru or shanach to a dhatu. So amrutaya plus shanach amrutaya mana. So that is the pratipadikam. Amrutaya manaha, amrutaya mana, amrutaya mana. So that's what I wanted to say. तत्रापि आत्मनेपदा परस्मैपदा इति द्विविधे अस्ति. सत्यम्. अस्तु, अन्ये प्रश्नाः सन्देहाः सन्ति वा अद्यतनकक्षायाः विषये? सुलभमेव किल अत्र कालिदासस्य श्लोकाः? महोदय, अहं सिग्नल् ग्रुप् मध्ये प्रेषितवती. पितृ स्वसुः इति
So पुत्र अपत्यं पुमान्. So पैतृ स्वसः इति उत्तरम् आगच्छति वा? पै. सो पि महोदय अस्ति, सो पै. महोदय तस्य कोविद पुस्तके 5-6 पृष्ठ ते अस्ति पितृष्वसुः अपत्यं पुमान् पैतृष्वस्त्रियः 8-6 पृष्ठसङ्ख्या 6 आम्. Astu. So we have 4 more shlokas to cover, and that will complete Raghuvansham for our class syllabus. Anybody can come on Saturday. No force. Prashnaha. I think COVID Sanskrit Bharati शनिवासरे अभ्यासवर्ग चालयति इति मन्ये. चालयति? Abhyasavarga, something like that, because last week I received a link from them. So Saturday 8 p.m. in Indian Standard Time. But I cannot be able to attend because I told you that I am not available on that day. That's why. Last Saturday I received the link from Sanskrit Bharati. So please share the link. It's okay. I will share in the Google. Because last year also for the Siksha, they conduct a class like that. Oh, you registered for the Pariksha. That's why you got that. Oh, Yes. So that is from Sanskrit Bharati, huh? Yeah, from Sanskrit Bharati. प्रेषयतु, कृपया प्रेषयतु. आम्. अस्तु. शनिवासरे कोऽपि न आगन्तुं शक्नोति, केवलं रुक्मिणी महोदय आगन्तुं शक्नोति. अस्तु, चिन्ता नास्ति. तदनन्तरं नवरात्रिः अस्ति. नवरात्रि पश्चात् कर्तुं नवरात्रेः पश्चात् शनिवासरं October 4th, and people come. No, I'm not. मया ग्रन्थालयं गन्तव्यम्. शनिवासरे भवती इतः पूर्वम् आगतवती किल? I have to go alternate Saturday. एवं वा? That's why. अन्य कोऽपि आगन्तुं शक्नोति वा? अक्टोबर् नवरात्रे पश्चात् आगन्तुं शक्नोमि. But if it is a Sanskrit Bharati class, the same time Saturday. I think तत् Sunday अस्ति. रविवासरे अस्ति. रविवासरे? अस्तु. एवं चेत् वयं अक्टोबर् मासस्य 4th दिनाङ्के मेलिष्यामः. So I just need 2 more classes. October 4th and October 8th. I didn't want to stretch it to October. Astu. October 4th confirmed from 3 people. Prashant Mahodaya. It's Sunday, yeah? रविवासरे अस्ति. न शनिवासरे. आं महोदय, प्रयत्नं करोमि. 4 जनाः. अस्तु. October 4th. Okay. I will see the video. क्षम्यतां. Yeah, it's okay. महोदय. No, it's okay. I don't want to put stress on everybody at the last minute. Right. अस्तु. अन्ये प्रश्नाः सन्देहाः न सन्ति चेत् तत्र समापयामः. धन्यवादाः.